कर्धमेन प्रजा भूता मयिदं भवकर्धमा
श्रियं वादयमे कुले मातरं पद्ममालिनीं आपस्सजन्तदिग्धानि दिग्क्रीडवतमे गृहे धियदेवीं मातरं श्रियं वादयमे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावः आर्द्रां यक्करिणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः तां आवाह जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं प्राभूतं दावोदाश्चोष्वान् विधेयं पुरुषानहं पद्महस्ते ओम शेत्वो चेत्वा वायवस्तो वायवस्ताद्यवसिता प्राप्तेत श्रेष्ठतमाय कर्मणाप्यायत्वं निया देवभागमुञ्जस्वती यस्वती प्रजापति रनिनी वा आयुष्मामावस्ते येषतमा पुंसकुंसो रुद्रस्य हेति हरिवो गणत्वो ध्रुवा अस्मिन्गो वदोस्यतामि ओम शंकरकर्णाय नमः ओम सर्वनेत्राय नमः ओम वीरसेनाय नमः ओम तुषेनाय नमः ओम जयाय नमः ओम बालशाखयोः ओम सिद्धाध्यक्षाय नमः ओम प्रकाशाय नमः द्वाराधभूमौ सत्याय नमः तोरणस्तम्भमुलयो जयाय नमः विजयाय नमः तोरणोपरिचक्रतुतीयमध्ये शेषाय नमः गोदायी धनदायी महाधने धनं मेखलां देवीं सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं मस्तश्वादविगोणसं प्रधानां भवसि माता आयुष्मन्तं करोतु मां चन्द्रामां लक्ष्मीशां सूर्यावां श्रियमीश्वरी चन्द्रसूर्याग्नि सर्वाभां श्रीमहालक्ष्मीमुपास्महे धनमग्ने धनं वायुधनं सूर्योधनं विशुः धनमिन्द्रो बृहस्पतिर्वर्णं धनमश्नुते गन्धपुष्पधूपदीप्ति अभ्यर्चयेत् पुष्पैः पूजानि आयने देवायने दुर्वारोहन्तर्ष्णि राष्ट्रपुण्डरीकानि समुद्रस्य गृहायने नानाविधपर्वणपुष्पाञ्जलिं समर्पयामि गन्धपुष्पधूपदीपै इति अभ्यर्चयेत् सामवेदं भवन्तः कुर्वन्तः पद्मप्रिये पद्मिनी पद्महस्ते पद्मालये पद्मधराय दाक्षे विश्वप्रिये विष्णुमनोरूपले तत्पादपद्ममयगन्धिरस्वा श्रीजाता श्रिया आनन्याय श्रियं वयोनिर्भव्यो ददातु श्रियं वसानामृतत्वमायान् भवन्ते सत्यानमिदामिदद्योन् श्रिय एवैनं तत्श्रियामानधाति सन्ततामृतवादकुलेनाय तन्नो लक्ष्मी प्रचोदयातु वाया
विश्रावन्तुनः मनोहिंसिता देवलोकां शुंशुञ्जगतविप्रज्ञारे या मा परिपालय उत्कर्षिण्ये नमः कीर्त्ये नमः शक्त्ये नमः पुष्टे नमः दुष्टे नमः इति अष्टलक्ष्मी मावाह्य महादेव्यै दिव्ये पत्नी धीमहि तन्नो लक्ष्मी प्रचोदयात् समर्पयामि वाद्यं समर्पयामि आचमनीयं समर्पयामि स्नानं समर्पयामि शुद्धोदका स्नानं समर्पयामि शुद्धाचमनीयं समर्पयामि लोटवस्त्रं समर्पयामि वस्त्रयुक्तं समर्पयामि ऊर्ध्वपुण्ड्रान् समर्पयामि यज्ञोपवीतान् समर्पयामि दिव्यश्रीचन्दनं समर्पयामि सर्वाभरणलङ्करणार्थे अक्षतान् समर्पयामि पुष्पैश्च पूजयामि फलनैवेद्यं निवेदयामि धूपमाग्रापयामि दीपं दर्शयामि धूपदीपान्तरं शुद्धाचमनीयं समर्पयामि गणमणिराजं दर्शयामि लक्ष्मीचरणदाक्षाङ्गदा चन्द्रदुष्पदे वास्तोष्पदे प्रतियान्यस्मान् सावेशो आननीवो भवान् यद्यमे प्रतितन्नो द्विषस्त्वं नेदिज्वरे चन्द्रदुष्पदे वास्तुपुरुषाय नमः वास्तोष्पदे प्रकरणो न एधिकयस्वानो गोभिरष्टे विरदोसा सत्याचारापितेन पुत्रं प्रवोर्षस्य जन्नोदभ त्रिपुरे चन्द्रदुष्पदे वास्तोष्पदे वास्तुदेवताभ्यो नमः ओम सुदर्शनाय नमः ज्वालाय नमः चक्रज्योत्यात् सुरदेवताभ्यो नमः गन्धपुष्पधूपदीपैत्यभ्यर्चयेत् अर्घ्यं समर्पयामि पाद्यं समर्पयामि आचमनीयस्नानं समर्पयामि शुद्धोदकस्नानं समर्पयामि शुद्धाचमनीयं समर्पयामि लोचवस्त्रं समर्पयामि वस्त्रयुग्मं समर्पयामि ऊर्ध्वपुण्ड्रान् समर्पयामि यज्ञोपवीतं समर्पयामि दिव्यश्रीचन्दनं समर्पयामि सर्वाभरणलङ्करणार्थे अक्षतान् समर्पयामि पुष्पैश्च पूजयामि धूपमाग्रापयामि दीपं दर्शयामि धूपदीपान्तरं शुद्धाचमनीयं समर्पयामि फलनैवेद्यं निवेदयामि ताम्बूलं समर्पयामि ताम्बूलार्थे अक्षतान् समर्पयामि मङ्गलहारीराजनं समर्पयामि मूर्तिमदानुवरिष्ठं राधापदं वानराजमुदं श्रीरामदूतं शिरसा नमामि ॐ तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो करुणः प्रचोदयात् शङ्करबालकाय नमः अर्घ्यं समर्पयामि पाद्यं समर्पयामि आचमनीयं समर्पयामि पञ्चामृतस्नानं शुद्धोदकस्नानं शुद्धाचमनीयं समर्पयामि लोटवस्त्रं समर्पयामि वस्त्रयुग्मं समर्पयामि ऊर्ध्वपुण्ड्रान् समर्पयामि यज्ञोपवीतं समर्पयामि दिव्यश्रीचन्दनं समर्पयामि सर्वाभरणलङ्करणार्थे अक्षतानि समर्पयामि पुष्पैश्च पूजयामि धूपदीपान्तरं शुद्धाचमनीयं समर्पयामि फलनैवेद्यं निवेदयामि प्रोक्षा परिशिष्य सोमाख्याः पूर्णं सहस्रारं भटो करणे सोमाय नमः ओम इंद्राय नमः ओम अग्निर्वाय वाय देवाय नमः वायवे वैरवीशाराय नमः ओम केशवाय नमः नारायणाय नमः माधवाय नमः गोविंदाय नमः विष्णुवे नमः सूर्याय नमः त्रिविक्रमाय नमः भावनाय नमः श्रीधराय नमः देवेशाय नमः रत्ननारायण दामोदराय नमः आवाय केशवाय देवताभ्यो नमः पालिकाल देवताभ्यो नमः शिराल देवताभ्यो नमः घटिकाल देवताभ्यो नमः ज्ञानावान गन्धपुष्पदीप्यर्चयेत् अर्घ्यं समर्पयामि पाद्यं समर्पयामि आचमनीयं समर्पयामि पञ्चामृतशुद्धोदकस्नानं समर्पयामि शुद्धाचमनीयं समर्पयामि लोटवस्त्रं समर्पयामि वस्त्रयुग्मं समर्पयामि
भूतपुण्डान् समर्पयामि यज्ञोपवीतं समर्पयामि दिव्यश्रीचन्दनं समर्पयामि सर्वाभरणकरणार्थे अक्षतान् समर्पयामि पुष्पैश्च पूजयामि धूमाग्रापयामि दीपं दर्शयामि धूपदीपान्तरं शुद्धाचमयं समर्पयामि फलनैवेद्यं वेदयामि मङ्गलमहानीराजनं समर्पयामि मानोऽयं ते घातवेदो कामष्टं पुरुषं जगतो ओम नमः के सांगस सर्वानाय वाय सर्वे पूजयामि ओम किं दोतं प्रणीमहे भूतानं श्वेदं अस्य यज्ञस्य सर्वं अग्नये नमः सांगाः धैर्याः सुवाहनः जगते पत्नी पुत्रपरिवारसमेतम् अग्निमावाहयामि स्थापयामि पूजयामि ओम यमाय पुत्र सांगस सर्वानाय साव्य पूजयामि ओम यमाय सोम सुरदाय मातुता मही अम्मत युतो अनंता यमाय पुत्र सांगस सर्वानाय ज्ञानवान षोडशोपचार सुप्रसिद्ध सुसना परतो बोधो ओम मूषणः परापरा निरुडे नामे विशेषस्सा संवाहनः जगते पत्नी पुत्रपरिवारसमेतम् वर्णमावाहयामि स्थापयामि पूजयामि अर्घ्यपाद्य गन्धपुष्प धूपदीप चतुरोपचार सुप्रसिद्ध सुसना परतो बोधो वेराजनाथ सांगस परिवाराय ध्यान आवाहनालि षोडशोपचार सुप्रसिद्ध सुसना परतो बोधो तमीशतानं निरतस्तुष्यतं यद्दिनो सेहो महेवे उषामे हवे रसामसद्रतारष्टा वायुदुस्ते ईशानाय प्रवे सांगस परिवाराय ध्यानावाहनालि षोडशोपचार सुप्रसिद्ध सुसना परतो भवतु ज्ञानं कृत्वा शाह गिरिटा कुण्डला श्रीवस्ता कौस्तुभा शंकर चक्र गदा प्रलयनगणत्र प्रशे ओम इंद्राय नमः पार्वताय देवाय कुबेराय महिषाय नमः टिकाकल्पस्थिताय देवता ओम विश्वक्सेनाय नमः वराय नमः नरसिंहाय नमः हनुमताय नमः ओम केशवाय नमः नारायणाय नमः माधवाय नमः गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय सीताराम श्रीपत्रं दामोदराय नमः जगते कामज्ञ सहस्रनामण्डिते येषाय भोगवीरेषु सृष्टिस्थित्यन्तं मुक्तिमयो मयूरकण्ठमाख्यामाम् एकवक्त्रं चतुर्भुजं शृङ्गचक्रकथाकारङ्गानन्दकादिविरुद्वलम् श्रीवत्सस्फुरितोरस्कं वनमालाविभूषितं किरीटावलयादिविराजितं पीताम्बरधरं सौम्यं जगदामादिकारणं परवासुदेवाद्भूतं श्रीगोपिसहितं विभुं वासुदेवं सुखासीनं ध्यायेदादित्यमण्डलात् सन्निरोध सामुख्य प्रार्थना स्वागत प्रतिमा अंगीकरणमुद्राक्रमेण दर्श्याः ओम अथ पुरुषो वै नारायणो कामयता प्रजास्पृजेति नारायणात्मानमजायते मन सर्वेन्द्रियाणि चाखं वायु ज्योतिरापः पृथ्वी विश्वस्य धारणे नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणादिन्द्रो जायते नारायणाद्वादशादित्याः रुद्राः सर्वाणि चन्द्रागंसि नारायणादेव सम्पद्यन्ते नारायणे प्रवर्तन्ते नारायणे बलीयन्ते ओमनित्यो नारायणः ब्रह्मनारायणः शिवश्च नारायणः चक्रश्च नारायणः कालश्च नारायणः दिशश्च नारायणः विधिश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः नारायण एवेदं सर्वं यद्भूतं यष्टभव्यं निष्कलङ्को निरञ्जनो निर्विकल्पो निराज्ञासिद्धो निर्मयो नारायणः शक्तियोऽस्ति अच्युतोऽहेमं वेदा स विष्णुरेव भवति स विष्णुरेव भवति नारायणाय प्रतिष्ठातुमित्येकाक्षरमिति द्व्यक्षरे नारायणाय पञ्चाक्षराणि वेदत्वे नारायणस्याष्टाक्षरमिति नारायणस्याष्टाक्षरपदत्येति नमोऽभ्रस्वरमायुर्वेदे इन्द्रदेहाय पञ्चमराय स्तोषं गो पञ्चमततो अमृतत्वमष्टोदेरतो अमृतत्वमष्टैरेति एवं वेद अत्यानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकार उकार मकार इति ताने कदा संवरत्तरेण धोपिते यक्त्वा उच्यते योगी जन्मसंसारबन्धना ॐ नारायणायेति मन्त्रो मातकः वैकुण्ठमुखलोकं गमिष्यति तदिदं परं पुण्डरीकं विज्ञानगरं तस्मात् निधाममात्रं ब्रह्मण्यो देवकीपुत्रो ब्रह्मण्यो मधुसूदनो
तमेकं नारायणं कारणरूपमकालपरब्रह्मो एतदर्वशिरो योनिते पापं नाशयति सायमधीयानो पापं नाशयति मध्यम कालीना विद्यकालकपालकात्मुच्यते सर्ववेदपारायणं किं लभते नारायण साहित्यमवाप्नोति श्रीमन्नारायण साहित्यमवाप्नोति एवं वेद सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु गोविंदा गोविंदा सर्वं जयति ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ओम महादेव्यै विद्महे देवी तन्नो लक्ष्मी प्रचोदयात् ओम नासन्ताग्निसिताभवाय धीमहि तन्नो रामचन्द्रः प्रचोदयात् दिव्यानन्दभवस्देवस्यानन्दनन्दभवस्तु असिस्वामिनाथ श्री भगवतो देवदेवोत्तमस्य श्री वेदान्तगुरुब्रह्मणायक सरिगतकुम्भनाय दक्षिणोत्तरस्य भरतशत्रघ्नर्मोदकाचार्य परिप्राजकाचार्य श्री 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 श्रीमन्नारायण जीएससी दिव्य श्रीचरण मंगला शास्त्रपूर्वक अच संकल्पित पांचात्मिक एकमुंडात्मक वार्षिक ब्रह्मोत्सव गर्भेन नित्य दिवसे चतुस्थानाचल गर्भेन वेद इतिहास पुराण दिव्य प्रबंध पाठे प्रथमतः ऋग्वेदमवतारय पुरोहितं यज्ञस्य देवमृत्यं ओदारं दत्तधातमो ॐ स्वस्ति यजुर्वेद पाठे यजुर्वेदमवतारय सामवेद पाठते सामवेदमवतारय उपनिषद पाठमवतारय ओम ब्रह्मविदाप्ने तस्माद्वाहे तस्मादात्मानमाकाशसम्भूतः आकाशाद्वायो वायोरग्ने अग्नेरापः अग्निपृथिवी पृथिव्या ओषधयः ओषधेभ्यो नमः इदं पुच्छं प्रतिष्ठा सीतारामचन्द्रस्वामिनः अज्ञातपाठप्रयत्ने श्रीमद्रामायणमवतारय अर्लोपाड श्रीमद्रामायणं श्री श्रीरामचंद्र परब्रह्मणे नमः देवतानां वचः पृथ्व्याचापि निवेद्यो दृष्ट एव सनातनः नगरस्य च पुत्राणां विनाशो अधिकजीविनाम् इत्यर्थे श्रीमद्रामायण वाल्मीकि आदिकाव्ये बालकाण्डे चतुर्विंशः सर्गः ओं स्वस्ति श्रीरामचंद्र परब्रह्मणे नमः इति श्री वाल्मीकि सुन्दराकाण्डे चतुर्दशसर्गः प्रारम्भः तस्यास्तद्वचनं श्रुत्वा हनुमान् हरियूदवः दुःखाविभूताय स्वदुःखाविभूताय सान्त्वमुत्तरमब्रवीत् ॐ स्वस्ति स्वामिनः स्तोत्रपाठप्रयत्ने शास्त्रणां स्तोत्रपाठमवतारय अर्लोपाड विष्णु सहस्रनामं विष्णुर्विष्णुर्वचकारो भूतभव्यभवद्प्रभुः भूतभूतभूतावो भूतात्मा भूतभावनः विष्णुर्वचकारो भूतभव्यभवद्प्रभुः भूतभूतभूतावो भूतात्मा भूतभावनः अर्लोपाड भगवद्गीता धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः पाण्डवाश्चैव किम कुर्वत सञ्जय धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामकाः पाण्डवाश्चैव किम कुर्वत सञ्जय ॐ स्वस्ति सीतारामस्वामिनः सुदर्शनशतकपाठप्रयत्ने सुदर्शनशतकम् अर्लोपाड सुदर्शनशतकम् रङ्गेश
Hey,
स्वाहा नित्यो सर्वच्छो सर्वंसो सर्वत्रो सर्वो सर्वदीपो सर्वधूपो दिव्यकल्याणोत्सव वेदो सर्वनिज्ञाचलोया सर्वोत्तम महान्तं गृह्णन्तो तदास्तु स्वाहा ग्रामवासिनां प्रकरणदा क्षेमस्थैर्य धैर्य विद्या आयुर्यष्टार्यत् निर्विज्ञा श्रीभवन्तं भवन्तं गृह्णन्तो तदास्तु स्वस्ति प्रजापरिपालयन्तां न्यायेन मार्गेण मेषा गोब्राह्मणेन शस्त्रं लोकां संस्थास्त्रो काले वशवज्ञपुत्री शारदी देशवक्षवरितो ब्राह्मण सुन्दरकृपया कावेरी वर्धतां काले काले वशतवासस्तेन्द्रनाथजयत वीरङ्ग श्रीशवर्धतां नतिसि स्वानसितां विश्वाग्नः सुप्रदीर्घं प्रातन्त्रं प्रान्तानि महोत्सवाङ्गत्वेन दिवसे प्रातःचतुस्सानान्तरङ्गत्वेन सुप्रदीर्घं सुप्रदीर्घप्रसन्नभवतो भवतु प्रातःज्ञानकर्म करिष्ये इति सङ्कल्प्य ओं भगवतो भगवतो भगवते स्तवकर्मकरिष्यामि भगवान् विस्मरीयामि स्वरूपस्य प्रवृत्तिस्वशेषदैकरशरीरम् अनेनात्मानं स्वार्थस्वकर्मसङ्गे कल्याणः आत्मा प्रातः अंतर्यामी श्रीमन्नारायण वेदे वेदायिन्द्रः परमात्मा श्रीमन्नारायण देवता आम बीजं ओम शक्ति मंगलकं शुक्लवर्णावधेसत्वं अनवयवं क्षेत्रं भगवताराधनार्थे श्री सहस्रनामो विदेकरल विष्णु स्वधैत्वा ओम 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 नमो शुक्लवर्णं ओम नमो स्वर्णवर्णं ओम ओम कृष्णवर्णं ओम नमो रक्तवर्णं ओम यं ओम कुंकुमवर्णं ओम नमो मध्ववर्णं ओम यं ओम वीरवर्णं ओम नमो स्वर्णवर्णं राधरण्यज्ञानकृत्वा ओम कुमुदावर्णाय ऊर्ध्ववर्णाय अक्षताभ्यां नमः ओम बन्धुवर्णाय महोदयाभ्यां स्वाहा ओम असतोत्पालवर्णाय वीरोत्ताय मध्यमाभ्यां नमः अब्धकेशवर्णाय लुकाय नामिकाभ्यां ओम भोजवर्णाय सहस्रोर्गाय अष्टकाभ्यां नमः असदीतिकुसुमवर्णाय विहोर्गाय नमः वशोर्णवो यामकन्यासकृत्वा ततो दक्षिणहस्ते ओम पद्माय नमः ओम यं ओम इति सर्वाङ्गले पादयोः ओम ओम मध्यमः क्लीं मूर्ध्नि शिरसे ओम नमो दीर्घधनि मध्यम नेत्रयोः ओम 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 इति अङ्गुष्ठानिकाभ्यां मुखे स्वाहा
Swah
Om Shiva Om Swaha, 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 Om Gangarai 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 Swaha, Om Namo Vainadeyaya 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 Swaha, Akshaya Swaha, Om Namo Dakshaya Om Namo Dakshaya Swaha, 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 Om Dakshaya Swaha, kita ada sesuatu yang sudah ada kasih saya kasih kerja dengan bisa yang bersabar ashya cipta sadarshanam cekram dwara maladi bhishanam sarvaroga pranam Sri Gurudeva ashya Rangge Jagati Karamesya Jagati Jagati Namaste Namakuraniya Namkuranaya Namaram Saudashanyanya Yeshidirastuja Savitramacchi Akya Akyandaka Rakshata Jagarakshata Unasaramna Bhagavato Lorakata Dudayo Ekta Vegatyaya Krishna Govinda Govinda Vallabhaya Paraya Paramahamsaya Paramatmane Parakarma Mantrayena Tantra Ushastra Jasai Samhara Samhara Mrityon Mojaya Mojaya Ayur Vardhaya Vardhaya Shagron Nashaya Nashaya Om Namo Bhagavate Mahasarashanaya Nitya Dvaramardikaya Sarvadushobhanaraya Muparbrahmane Varanjo Vishe Om Ram Sahasraram Saudashanyadhyana Dishvidishid Rastutya Savitramacchi Vakya Vakyandakaraksha Jagaranka Unaswadamna Dokhatu Duragajat Dividrividuram Dhamaikalya Kalya Dvarajajayamana Vidadavatam Vipsya Vipsidani Om Ram Sahasraram Vatsvaha Sadarshanaidam Pratyutra Paramayukai Namaste Mahavishmundalam Namdharmadham Krishnameshanam Bhatram Pranjam Pranjanamamyaham Lakshmi Narasimhaya Swaha Lakshmi Narasimhaya Idam Pratyutrayamayogay Namaste Raktalaka Sevam Pragri Bhumau Dhome Ravige Diviparikasyam Ektavet Devanamna Bhugayasya Bhugay Vahatma
Sahasram
भूस्य साम्यं लक्षं वस्त्रं प्रभोगे अजितसुदेयो दुष्टयो वः ओम दर्शनाय मित्रते कुत्रते च तारास्तारादीरोस्य नल नवदस्वैरमनीरमलाक्षि शंसन्नीतन्नमस्ता यदि देशने राजा श्वस्ते कृष्णाय प्रवता प्रभवता प्रमयक्रमता ओम ब्रह्मसहस्रं स्वाहा सुदर्शनाय इदं वीरं महाविष्णुं सर्वलोकं वसिंहं भीषणं भद्रं प्रत्याप्रजनाम्यहं ओम सुराय नमः प्रत्या स्थातुं यत्र
तस्तात् प्रबोधितया पोषदीनां दीक्षणां प्रत्यं नमाम्यहम् ॐ शं लक्ष्मीनारायणाय स्वाहाय इदं नक्षत्रक्षोधबोधे प्रकरविकीर्णाग्नेति दासावदाना धीरे विशंति सिंधुपुरा नद धर्मदेवी ओम रंगहस्रारं पट्स्वादर्शनाय इदं गंभीरं महाविष्णुं गणन्तं सर्वदोषं भेषणं भद्रं मृत्युं नमाम्यहं शं लक्ष्मीनारायणाय स्वाहाय इदं नोऽहं ज्ञानवाना मयसमय विभावालभ्यजाद्वल्यमाने भक्ताय महात्रीरजपर्यते स्वस्थभागा सोत्रे ब्रह्मादिगीतै मुखरपरिहरं सागरस्राप्रयोगं प्राप्तानन्द्रामदत्तं प्रतिरविभो प्राप्तितं प्रस्तुतां महा ॐ श्रीं ह्रीं क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय हराय परमपुरुषाय परमात्मने परगर्ममन्त्रयन्त्रयन्त्र औषधास्त्रशस्त्राय संहर सेवनादे
मृत्युं नमाम्यहम् ओम शं लक्ष्मीनारायणाय स्वाहा लक्ष्मीनारायणाय इदम् ब्रह्मेशो प्रमाणं भोविरक्षो सम्मोदितानां देवैया देवतानां धनुर्धरिभोः पिण्डिका सिंहभाजा तत्तत्तामान्त सीमा विभजने भानन्दाय भूमानं भूयसां बोधि शतशगते बासराणां ओम सहस्रारं स्वाहा सुदर्शनाय इदम् ब्रह्मेण महाविष्णुं जगन्तं सर्वतोमुखं नृसिंहभीजं भद्रं मृत्युं व्याकुर्वाणारवन्देर्विदरतु
Om
सर्वलोकलो लक्ष्मीं भद्रं मृत्योर्मुक्तिर्नमाम्यहम् ओम नमो लक्ष्मीनारायणाय स्वाहा लक्ष्मीनारायणाय इदम् अहं सौन्दर्यका प्रतिर्जनं प्रौढसंसारकन्या दुराधन्याधन्यान्मादिर्निस्थापिस्थापयन्ति विश्रान्तिं शाश्वतीं ज्ञाने निर्मितापितराजस्यमामि कन्यन्मोक्षमानः विगजरिता साक्षी साक्षी ओम श्री ह्रीं क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय हराय परमपुरुषाय परमात्मने हरामन्त्रयन्त्रतन्त्र औषध अस्त्रशस्त्राणि संहर मृत्योर्मोदय वर्धय आयुर्वर्धय वर्धय शत्रुर्नाशय नाशय ओम नमो भगवते महामधुराय दीप्ते द्वारामृताय सर्वनिक्षोभहराय ओम ब्रह्मणे वरन्दोलिने उग्रं वीरं महाविष्णुं नरं सर्वलोकलो ब्रह्मेशं भद्रं दुर्गारुद्रं नमाम्यहम् ओम शुं लक्ष्मीनारायणाय स्वाहा लक्ष्मीनारायणाय वरं सुदर्शनभगवान् की जय भगवान् की जय नारायणाय श्रुतिपदपठनं देवरात्रिणेषु स्वस्तेवेदवत्यो वैरतिर्याकादरण्यस्तशाला मन्दाक्षं यत्यमन्थं प्रतिवदुकैरविदोत्प्रातधर्मैः अक्षं सुदर्शनं दक्षभयतो भवतामे नमानान्तराय ओम रक्षःसारं स्वाहा सुदर्शनाय इदम् ब्रह्मेण महाविष्णुं ददन्तं सर्वलोकलो लक्ष्मीं भद्रं मृत्योर्मुक्तिर्नमाम्यहम् ओम शुं लक्ष्मीनारायणाय स्वाहा लक्ष्मीनारायणाय इदम् व्यस्तं स्कन्धं येन ओम रक्षःसारं स्वाहा सुदर्शनाय इदम् ब्रह्मेण महाविष्णुं ददन्तं सर्वलोकलो लक्ष्मीं भद्रं मृत्योर्मुक्तिर्नमाम्यहम् शुं लक्ष्मीनारायणाय स्वाहा लक्ष्मीनारायणाय इदम् दीक्षां सङ्ग्रामहत्रे महरितवदो दिव्यभिः संहताभिः सिंहारे सप्तजिह्ने नवलहवे तुहिनो निमितुमः वैकुण्ठाग्रस्य बन्धं महदेव्यपिण्डिकावेदिमध्ये दिश्यादिभ्यदेश्यां पदयोगतामक्षतोन्मेषमक्षम् ॐ रथसहस्रारं स्वाहा सुदर्शनाय इदम् ब्रह्मेण महाविष्णुं ददन्तं सर्वलोकलो लक्ष्मीं भद्रं मृत्योर्मुक्तिर्नमाम्यहम् ॐ शुं लक्ष्मीनारायणाय स्वाहा लक्ष्मीनारायणाय इदम् धनुजविदस्पष्टदानोत्समाः चतुस्तम्भे रमाणां शिरसि निपतदस्मस्तमुद्रास्तिबुद्धे रक्ते तद्व्यक्तपुटे पीठमुदर्जवीर्याय दत्ते अध्यक्षस्सादिभङ्गं जनयुतां कीर्तं कीर्तं वः ओम रथसहस्रारं स्वाहा सुदर्शनाय इदम् ब्रह्मेण महाविष्णुं ददन्तं सर्वलोकलो लक्ष्मीं भद्रं मृत्योर्मुक्तिर्नमाम्यहम् ओम शुं लक्ष्मीनारायणाय स्वाहा लक्ष्मीनारायणाय इदम् उन्मीलापद्मनागां नरयुगं बाहुनायन्मलारे दीप्तानरश्मेन धारां नैव युक्तारकं विष्णवस्याः शरीरेशार्गस्य यद्धात् अक्षं वक्षेपदित्वा परिगणयतो वस्तगतीष्टामधिष्ठाः सहस्रारं स्वाहा सुदर्शनाय इदम् ब्रह्मेण महाविष्णुं ददन्तं सर्वलोकलो लक्ष्मीं भद्रं मृत्योर्मुक्तिर्नमाम्यहम् शुं लक्ष्मीनारायणाय स्वाहा लक्ष्मीनारायणाय इदम् एतत्स्वाङ्गोणं स्वाहरिधर्वेण्याक्षमक्षक्तवाद प्रादुर्बोधप्रबोधक्षतकसंहितान्यमुद्रां समुद्राम् उन्मीयन्ति शुकावै रूपासमेरं चेतत्यन्ति अक्षं चक्रसत्ता मगशशिं दाल्चीं शेकुशीं वा ओम रथसहस्रारं स्वाहा सुदर्शनाय इदम् ब्रह्मेण महाविष्णुं ददन्तं सर्वलोकलो लक्ष्मीं भद्रं मृत्योर्मुक्तिर्नमाम्यहम्
Aksha, Aksha,
श्रीराधाचक्रोणवर्ती यस्येन सदाम्ना निगमविजयक्षेमवन्दितिमाना भूया सौदर्शनो वा प्रतिपपुरुषा पौरुषाय सहस्रारं
पूर्वाणां सांवराय गतजननस्ते प्रप्रशस्तिं दुःखां दुग्धाब्दिवासं मयर्षशूनाशीर्वासीरवम् सहस्रारं तत्स्वाहा कृष्णाय इदं ब्रह्मेण महाविष्णुं जलन्तं सर्वभौमं तदेनुमे इदं भद्रं प्रत्योर्मुक्तिर्माम्यहम् ॐ लक्ष्मीनारायणाय स्वाहा लक्ष्मीनरसिंहाय इदं षड्दोषाय वाय प्राणरदुस्तानिते वैदते इतरा प्रयुक्ता प्रातः वर्तमाने निर्दित्यं प्रत्यनेकं निरवधिवचनस्ते काश्मीरत्वं पत्यं विश्वसदाश्रां प्रजबोधो हेतिरद्रा धर्म
चक्षुषा कथा पुरुषकृता कविदुर्जानतां प्रमुज्ज्वलाग्रं वेक्रमस्य चरणां निर्यमदे मोदानन्तरेश्वरे अगडाबलं वन्दे यदाबलं चतुर्थे उत्तरं भागं चित्रे द्राविडः మనోహర్ గారు వారి ఒక సంకల్పం చేసుకున్నారట. ఏంటంటే అయోధ్య రాముడికి సీతమ్మకు చీర ఏదైతే పంపినారో అది మన ఇందూరు సుభాష్ నగర్ రామాలయంలో సేవించుకోవాలని హరిప్రసాద్ గారు సిరిసిల్ల మగ్గంపై నేర్పించి ఇక్కడ తీసుకొచ్చినారు. కాబట్టి మనము చూసిన వాళ్ళు సేవించుకున్న వాళ్ళు అందరూ రాముడి కృపకు పాత్రలైతే కొంచెం అందరూ మంచిగా చూడండి. చాలా చాలా జై శ్రీరామ్, జై శ్రీరామ్, జై శ్రీరామ్, జై శ్రీరామ్, జై శ్రీరామ్, జై శ్రీరామ్. గుడి మోగిపోవాలా, ఎవరు మాట్లాడట్లేదు, గట్టి చెప్పండి. అందరికీ రాముడి ప్రసాదం పెట్టాను, గట్టి చెప్పండి. రాముడు నారాజు కావద్దని వాళ్ళు రాముడికి కూడా మంచకి బార్డర్ని బంగారంతో చేయించారు. చీర కాకుండా మంచకి కూడా బంగారం ఉంది. Yeah.
భక్తులందరూ కూడా తొందరగా 6 గంటలకు వచ్చి పూజా కార్యక్రమంలో పాల్గొని స్వామివారికి సమర్పించేటువంటి నూతన వస్త్రాలు ఈసారి విశేషించి ఆచార్యుల యొక్క మంగళాశాసనాలతో భగవంతుని యొక్క అనుగ్రహం చేత మనందరికీ పూర్తిగా లభించినటువంటిది. బంగారంతో ఉన్నటువంటి చీరని సీతమ్మ వారికి, బంగారంతో నేసినటువంటి పట్టు వస్త్రాలు స్వామివారికి కూడా సమర్పించుకొని సాయంత్రం స్వామికి సమర్పించి కళ్యాణానికి ముస్తాబు చేసుకొని రేపు జరిగేటువంటి కళ్యాణ మహోత్సవంలో అందరము పాల్గొని స్వామివారి యొక్క అనుగ్రహాన్ని పొందుతారు. శ్రీరామనవమి సందర్భంగా సుభాష్ నగర్ శ్రీరామాలయము గత 20-25 సంవత్సరాల నుంచి చాలా పెద్ద ఎత్తున కార్యక్రమాన్ని ఇక్కడ చేస్తుంటారు. అనేక మంది రాముడి యొక్క కళ్యాణం కూడా రేపు ఉంటుంది, అన్నదాన కార్యక్రమం ఉంటుంది. చాలా పెద్ద ఎత్తున గత 30 సంవత్సరాలు మేము కూడా రెగ్యులర్గా వస్తుంటాము. ఏర్పాట్లు చూస్తుంటే చాలా బ్రహ్మాండంగా ఉన్నాయి. వేద పండితులు కానీ ఇక్కడ ఉన్న కమిటీ వాళ్ళు కానీ చాలా పెద్ద ఎత్తున వారి సేవలు అమోఘం ఉంది. ఇక్కడ చాలా సంతోషంగా ఉంటుంది. రామచంద్రుడి దర్శనం అంటే అమ్మవారి దర్శనం, మహాలక్ష్మి అమ్మవారు, రామచంద్రుడు, సీతారామ లక్ష్మణ స్వామి, ఆల్వార్ గోదావరి గారు ఇక్కడ ప్రతి సంవత్సరము జిఆర్ స్వామి ఆశీర్వాదంతో, చిన్న జిఆర్ స్వామి ఆశీర్వాదం ఇక్కడ చాలా పెద్ద ఎత్తున వారు కూడా ఇక్కడికి సందర్శిస్తారు. ఇక్కడ భక్తులు కూడా ఆయన వచ్చిందంటే చాలా బాగుంటుంది. అనేక కార్యక్రమాలు ప్రతి సంవత్సరంలో గత 2-3 సంవత్సరంలో 3-4 సంవత్సరాలు పెద్ద ఎత్తున ప్రోగ్రాం చేస్తారు. కమిటీ వారికి మా తరఫున ప్రత్యేకమైన ధన్యవాదాలు. రేపటి కార్యక్రమానికి అందరి సహకారము పెద్ద ఎత్తున ప్రజలందరూ వచ్చి శ్రీరాముడి యొక్క కళ్యాణానికి అందరూ పాల్గొనవలసిందిగా మేము అందరూ విజ్ఞప్తి చేస్తాం.